अहं रुद्रेभिः वसुभिश्चराम्यहं आदित्यैरुत विश्वदेवै अहं मित्रावरुणो भावी भरमहं इन्द्रजनीयहमश्विनो भा अहं सोम महानसं विभरम्यहं त्वष्टारमुत भूषणं भगं अहं दधामि द्रवीणं हविष्मते सुप्राव्ये यजमानाय सुन्नते अहं रष्ट्रीसङ्गमनी वसूनां चिकित्सीप्रथमाय यज्ञानां ताङ्गमादेवा वदधु पुत्रा भूरिस्थत्रं भूर्यावेशयन्तीं मया सुवन्नमत्ति यो विपश्यति यः प्राणीति ज इंसेणोत्तुक्तम् अमन्तवमान्त उपक्ष्यन्ति श्रुधि श्रुतश्रद्धिवन्ति वदामि अहमेव स्वयमिदं वदामि जुष्टन् देवेभिरूतमानुषेभिः यं कामये तं तमुग्रं क्रीणोमि तं ब्रह्माणं तं ऋषिं तं सुमेधम् अहं रुद्राय धनुरातनोमि ब्रह्मदिविशे सर्वे हन्त बाहु अहं जनाय समदं क्रीणम्यहं द्यावा पृथिवी आविवेश अहं शूवे पीतरमश्यमूर्धन् मम योनि रप्सन्तः समुद्रे ततो वितिष्ठे भुवनानुविश्व तामं द्यन्वस्म णोपस्पृशामि अहमेव वातैव प्रवम्या रभमाणा भुवनानि विश्वा परो दीवा पर एना पृथिव्यै तावति महीना सम्बभूव ॐ तत्सत् इति ऋग्वेदक्तं देवि सूक्तं समाप्तम्। ॐ नमश्चण्डिकायै ॐ जय त्वं देवि चामुण्डे जय भूतापहारिणि जय सर्वगते देवि कालरात्रि नमस्तु ते जयन्ती मङ्गलाकाली भद्रकाली कपालिनी दुर्गा शिवाक्षमाधात्री स्वाहा स्वधा नमस्तु ते मधुकैटभविध्वंसी विधात्री वरदे नमः रूपं देहि जयं देहि यशो देहि दिशो जहि महिषासुरनिर्नाशी विधात्री वरदे नमः रूपं देहि जयं देहि यशो देहि दिशो जहि धूम्रनेत्रवधे देवी धर्मकामार्थदायिनी रूपं देहि जयं देहि यशो देहि दिशो जहि रक्तबीजवधे देवि चरणमूलविनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जहि निशुम्भशुम्भनिर्नाशि त्रैलक्यशुभदे नमः रूपं देहि जयं देहि यशो देहि दिशो जहि वन्दिताङ्घ्री युगे देवि सर्वसौभाग्यदायिनी रूपं देहि जयं देहि यशो देहि दिशो जहि अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जहि नौतेभ्यः सर्वदा भक्त्या चापरणे दुरितापहे रूपं देहि जयं देहि यशो देहि दिशो जहि
स्तुवादिभ्यो भक्तिपूर्वं त्वं चैलिते व्याधिनाशिनि रूपं देहि जयं देहि यशो देहि दिशो जहि चैलिके सततं युद्धे जयन्ती पापनाशिनि रूपं देहि जयं देहि यशो देहि दिशो जहि देहि सौभाग्यमारोग्यं देहि देवी परं सुखं रूपं देहि जयं देहि यशो देहि दिशो जहि विधेहि देवि कल्याणं विधेहि विपुलां श्रियं रूपं देहि जयं देहि यशो देहि दिशो जहि विधेहि दिशदाननाशं विधेहि बलमुच्चकै रूपं देहि जयं देहि यशो देहि दिशो जहि सुरासुर शिरोरत्न निघृष्ट चरणाम्बुजे रूपं देहि जयं देहि यशो देहि दिशो जहि विद्यावन्तं जशस्वन्तं लक्ष्मीवन्तं च मांकुरु रूपं देहि जयं देहि यशो देहि दिशो जहि देवी प्रचंड दुर्दंड दैत्यदर्पनिषूदिनी रूपं देहि जयं देहि यशो देहि दिशो जहि प्रचंड दैत्यदर्पगनि चैलिके प्राणतायमि रूपं देहि जयं देहि यशो देहि दिशो जहि चतुर्भुज चतुर्वक्त्र संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि दिशो जहि कृष्णेन संस्तुत देवी शश्वद्भक्त्या सदाम्बिके रूपं देहि जयं देहि यशो देहि दिशो जहि हिमाचलसुतानाथ संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि दिशो जहि इन्द्राणी पतिषद्भाव पूजिते परमेश्वरी रूपं देहि जयं देहि यशो देहि दिशो जहि देवी भक्तजनोद्दाम दत्तानन्ददयेम्बिके रूपं देहि जयं देहि यशो देहि दिशो जहि भर्यां मनोरमां देहि मनोवृत्त्यनुसारिणीं रूपं देहि जयं देहि यशो देहि दिशो जहि तारिणी दुर्गसंसार सागरस्याचलोद्भवे रूपं देहि जयं देहि यशो देहि दिशो जहि इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठिन्नरः सप्तशूतिं समारध्य वरमाप्नोति दुर्लभम् इत्यर्गलस्तोत्रं समाप्तम्। मार्कण्डेय उवाच विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयाः प्राप्तिनिमित्ताय नमः सोमार्धधारिणे सर्वमेतद्विजानीयानमन्त्राणामपि कीलकं सोऽपि क्षेममवाप्नोति सततं जप्यतत्परः सिद्ध्यन्तु चाटनादीनि कर्माणि सकलान्यपि एतेन स्तुवतां देवीं स्तोत्रवृन्देन भक्तितः न मन्त्रो नौषधं तस्य न किञ्चिदपि विद्यते विना जप्येन सिद्ध्येत सर्वमुच्चाटनादीकं समग्राणि अपि शेत्स्यन्ति लोके शङ्कामिमंहरः कृत्वा निमन्त्रयामाश सर्वमेवमिदं शुभं स्तोत्रं वैचण्डिकायास्तु तच्च गुज्जं चकारसः स प्राप्नोति सुपूर्णेन तान् यथा वन्निमन्त्रिणां
सोऽपि क्षेममवाप्नोति सर्वमेव न संशयः। कृष्णायां वा चतुर्दश्यां मुष्टम्यां वा समाहितः ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितं यो निष्कीलान् विधायैनं चरणेन जपति नित्यशः स सिद्धः स गणः शोध गन्धर्वो जायते ध्रुवं न चैवापाटवन्तस्य भयं कापि न जायते नापमृत्युवशं जाति मृते च मक्षमाप्नुयात् यत्वा प्रारभ्य कुर्वीत जगुर्बाणो विनश्यति ततो गत्वैव सम्पूर्ण मीदं प्रारभ्यते बुधै सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जप्यमिदं सदा शनैस्त्यू जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्यतै भवात्येव समग्रापि तत् प्रारभ्यमिव तत् ऐश्वर्यं तत्प्रसादेन सौभाग्यारोग्यमेव च शत्रुहानि परोमक्ष स्तूयते शानकिञ्जनैः चणिगान् हृदयेनापि यः स्मरेत् सततं नरः हृद्यं काममवाप्नोति हृदि देवी सदा वशेत् अग्रतो महादेव क्रीतं कीलकबाराणं निष्किलं च तदा कृत्वा पठितव्यं समाहितै इति कीलकस्तवः समाप्तः। सतानीक उवाच यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणं जन्नकस्य चिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्म उवाच अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं दिव्यास्तु कवचं पूर्ण्यं तश्रेणुस्व महामुने प्रथमं शैलपुत्रीति द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्डेति कुष्माण्डेति चतुर्थकं पञ्चमं स्कन्दमातेति षष्ठं कात्यायनी तथा सप्तमं कालरात्रीति महागौरीति चष्टमं नवमं सिद्धिदत्रीति नवदुर्गाः प्रकीर्तिताः उक्तान्येतानि नामानि ब्रह्मणैव महात्मन। अग्निना दध्यमानास्तु शत्रुमध्य गतारणे विषमे दुर्गमे चैव भयार्तः शरणं गताः न तेषां जायते किञ्चिदशुभं रणसङ्कटे आपदं न च पश्यन्ति शोकदुःखभयङ्करीं जैस्तु भक्त्या स्मृता नित्यं तेषां वृद्धि प्रजायते प्रेतसंस्थाज चामुण्डा बाराही महिषासना ऐन्द्रीगजसमारूढा वैष्णवी गरुडासना नारसिंही महावीर्या शिवदूती महावला माहेश्वरी वृषारूढा कौमारी शिखी वाहना ब्रह्मी हंससमारूढा सर्वाभरणभूषिता लक्ष्मीः पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना इत्येता मातरः सर्वाः सर्वयोगोसमन्विताः नानाभरणसौभाढ्या नानारत्नोपशोभिताः श्रेष्ठैश्च मौक्तिकैः सर्वा दिव्यहारप्रलम्बिभिः इन्द्रनीलैर्महानीलैः पद्मरागैषु शोभनैः दृश्यन्ति रथमारूढा दिव्याः क्रोधसमाकुलाः शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं
कीटकन्तुमरञ्चैव परशुपाशमिव च कुन्तायुधं च खड्गं च सर्गायुधमनुत्तमं दैत्यानां देहनाशाय भक्तानां भयाय च धारयन्त्यायुधा नित्यं देवतानां हिताय वै नमस्तेस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनि त्राहीमां देवि दुष्प्रेक्ष्ये शत्रूणां भयवर्धिनि प्रत्यां रक्षतु मामैन्द्री अग्नेयामग्निदेवता दक्षिणे चैव वाराही नैऋत्यां खड्गधारिणी प्रतीक्ष्यां वारुणी रक्षेत् वायव्यां वायुदेवता उदिच्यां दिशिकौबेरी वैशाल्यां शूलधारिणी ऊर्ध्वं ब्रह्मी च मां रक्षेदनस्तात् वैष्णवी तथा एवं दशो दिश रक्षेत् चामुण्डा सववाहना जया मामग्रतः पातु विजया पातु पृष्ठतः अजीता वामपार्श्वेतु दक्षिणे चापराजिता शिखांग मे द्योतिनी रक्षे दुमामुद्निपवस्थिता मलाधोरी ललाटे च भुवर मध्ये च शशिनी नित्रयोश्चित्रनेत्रा च जोमघण्टा तु पार्श्वे सङ्खिनी चक्षुषोर्मध्ये श्रुत्तयोर्दारवासिनी कपलौ कालिका रक्षेत् कर्णामूले च शङ्करी नाशिकायां सुगन्धा च उत्तरौष्ठे च चर्चिका अधरे चामृतकौला जिह्वायां च सरस्वती दन्तान् रक्षत् कौमारी कण्ठमध्ये तु चण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके कामाख्या चिबुकं रक्षेत् वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशधनुर्धरी नीलग्रीवावही कण्ठे नलिकां नलकूवरी खड्गधारिन्भौ स्कन्धौ बाहु मे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेत् अम्बिका चङ्गुलिस्तथा नखान् सूरेश्वरी रक्षेत् कुक्षौ रक्षे नरेश्वरी स्तनौ रक्षेन महादेवी मनः शोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेत् गुज्जं गुज्जेश्वरी तथा मेढ्रं रक्षतु दुर्गन्धा पायुं मे गुज्जवासिनी कट्यां भगवती रक्षे दुरूमे घनवाहना जंघे महाबला रक्षे जानू माधव नायिका गुल्फयोर नारसिंही च पादपृष्ठे च कौशिकी पादाङ्गुलिश्रीधरी च तलंग पदलवासिनी नखान्तंस्त्राकराली च केशाङ्गश्चैवोर्ध्वकेशिनी रोमकूपानि कौमारी त्वचं योगेश्वरी तथा रक्तमंसां वशां मज्जां अस्थिमेदश्च पार्वती अन्त्राणी कालरात्री च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कक्षे चूडामणिस्तथा ज्वालामुखिनखज्वाला मभेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षेत् छायं छत्रेश्वरी तथा अहंकारं मनोबुद्धिं रक्षेन् मे धर्मधारिणी प्राणापानौ तथा ज्ञान मूदानं च समानकं वज्रहस्तातु मे रक्षेत् प्राणान् कल्याणशोभना रसेरूपे च गन्धे च शब्देस्पर्शे च योगिनी सत्त्वां रजस्तमश्चैव रक्षेन्नारायणी सदा आयुरक्षतु वाराही
धर्मं रक्षतु वैष्णवी यशा कीर्तिंच लक्ष्मींच सदा रक्षतु वैष्णवी गत्रो मिन्द्राणी मे रक्षेत् पशून् रक्षेत् च चण्डिका पुत्रान् रक्षेन् महालक्ष्मीर्भर्यां रक्षतु भैरवी धनेश्वरी धनं रक्षेत् कौमारी कन्यकां तथा मार्गं क्षेमं करी रक्षेत् बीजया सर्वतः स्थिता रक्षाहीनं च जत्स्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी दुर्गे दुर्गापहारिणी सर्वरक्षाकरं पूण्यं कवचं सर्वदा जपेत् इदां रहस्यं विप्रर्षे भक्त्या तव मयोदितं दिव्यास्तु कवचेनैव मरक्षीत तनुः सुधीः पादमेकं न गच्छेत्तु यदिच्छेच्छुभमात्मनः कवचेनावृतो नित्यं यत्र यत्रावतिष्ठते तत्र तत्रार्थलाभः स्यात् बीजयः सर्वकालिकः यं यं चिन्तयते कामं तं त्वं आप्नोति लीलया परमैश्वर्यमतुलं प्रावनत्य विकलः पुमान् निर्भयो जायते मर्तः संग्रामेश्व पराजितः त्रैलक्ये च भवेत् पूज्यः कवचेनावृतः पुमान् इदं तु देव्याः कवचं देवानामपि दुर्लभं यः पठेत् प्रयतो नित्यं ईशं यं श्रद्धयान्वितः देवि वश्या भवेत्तस्य त्रैलक्ये चापराजितः जीवेद्वर्षशतं शक्रमपमृत्युविवर्जितः नश्यन्ति व्याधयः सर्वे लुता विस्फोटकादयः स्थावरं जङ्गमं वापि कृत्रिमं वापि यद्विषम् अभीचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराः खेचराश्चैव कुलजाश्च पदेशजाः सहजाः कूलिका नागा डाकिनी शाकिनी तथा अन्तरिक्षचरा घोरा डाकिन्नश्च महारवाः ग्रहभूतपिशाचश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालाः कुष्माण्डाभैरवादयः नश्यन्ति दर्शनात्तस्य कवचेनावृतो हीयः मानन्नतिर्भवेद्रग्स्तेजवृद्धि परा भवेत् जशो वृद्धिर्भवेत् पुंसां कीर्तिवृद्धिश्च जायते तस्माद् जपेत् सदा भक्तः कवचं कामदं मुनि जपेत् सप्तशतीं चरणीं कृत्वा कवचमादितः निर्विघ्नेन भवेत् सिद्धिश्चण्डी जपसमुद्भवा यावद् भूमण्डलं धत्ति सशैलवनकाननं तावत् तिष्ठति मेदिन्यं जपकर्तुर्हिसन्तति देहान्ते परमं स्थानं यत्सूरैरपि दुर्लभं सम्प्राप्नोति मनुष्योऽसौ महामाया प्रसादतः तत्र गच्छति भक्तसौ पुनरागमनं नहि लभते परमं स्थानं शिवेन समतां व्रजेत् इति श्रीहरिहर ब्रह्म विरचितं दिव्याः कवचं समाप्तम्। ॐ नमश्चण्डिकायै। मार्कण्डीय उवाच ॐ सावर्णिः सूर्यतनयो यो मोनुः कथतिष्टमः निशामयतरुत्पत्तिं विस्तराद्गततो मम
महामायानुभावेन यथा मन्नन्तराधीपः स बभूव महाभागः सावरणैः स्तनयोरवेः स्वारचीषन्तरे पूर्वं चैत्रवंशसमुद्भवः सुरथो नाम राजाभूत् समस्ते क्षीतिमण्डले तस्य पालयतः सम्मत् प्रजाः पुत्रानि बौरसान् बभूवुः शत्रवो भूपाः कुलाभिध्वंसीनस्तथा तस्य तैरभवद्युद्धमतिप्रबलदण्डिनः नूनैरविशदैर्युद्धे कुलाभिध्वंसीभिर्जितः ततः सपूरमायातु निजदेशाधीपोऽभवत् आक्रान्तः स महाभाग त्वैस्तदा प्रबलारिभिः अमात्तैवर्लिभिर्दुष्टैर्दुर्बलस्य दूरात्मभिः कोशबलं चापर्हीतं तत्रापि स्वपुरे ततः ततो मृगयाव्याजेन हृतशम्यः स भूपतिः एकाकी हयमारुध्य जगामगहनवनं स तत्राश्रममद्राक्षीत् द्विजवर्जस्य मेधसः प्रशान्तश्वापदाकीर्णं मुनिशिष्योपशोभितं तस्थौ कञ्चित् सकालञ्च मुनिना तेन सत्कृताः इतश्चेतश्च विचरन् तस्मिन् मुनिवराश्रमे शोचिन्तयत्तदा तत्र ममत्वाकृष्टचेतनः मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मदभृत्तैस्तैरसद्वृत्तैर्धर्मतः पाल्यते न वा न जाने स प्रधानो मे सुरः स्त्री सदा मदः ममावैरिवशं जातः कान् भोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादधुनुभोजनै अनुवृत्तिं ध्रुवं त्यज्या कुर्वन्तन्यमहीं भ्रीताम् असम्मग्वयशीलैस्तै कुर्वद्भिः सततं वयं सञ्चीतः सोऽपि दुःखेन क्षयं कोशो गमिष्यति एतच्चान्नच्च सततं चिन्तयामाश पार्थिवाः तत्र विप्राश्रमाभ्यासे वैश्यमेकदर्शसः सपृष्टस्तेन कस्तम्भो हेतुश्चागमनेत्रकः स शोक इव कस्मात्त्वं दुर्मना इव लक्ष्यसे इत्याकर्णया वचस्तस्य भूपते प्रणयोदितं प्रत्युवाच सटं वैश्यः रस्रयावनतो नृपं वैश्य उवाच समाधिर्नाम वैश्योह मुत्पन्नधनिनाङ्कुले पुत्रदारैर्निरस्तश्च धनलोभादसाधुः विहीनश्च धनैर्दारैः पुत्रैरादाय मे धनं वनमभ्यागतदुःखी निरस्तश्चाप्तबन्धुभिः सोऽहं न वेद्मि पुत्राणं कुशलाकुशलादिनीकं प्रवृत्तिं स्वजनानं च दाराणाञ्च प्रसंस्थितः किन्नु तेषां गृहे क्षेम मक्षेमं किन्नु साम्प्रतं कथान्ते किन्नु सद्वृत्ता दुर्वृत्ताः किन्नु मे सूताः राजोवाच जैर्नीरस्त भवान् लुब्धैः पुत्रदाराधिवीर्धनैः तेषु किं भवतः स्नेह मनुबध्नाति मानसं वैश्य उवाच एवमेतद्जताप्राह भवानस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः यै सन्तज्ञा पितृस्नेहं धनलुब्धैर्निराकृताः अतीश्वजनहार्दं च हार्दीते श्रेव मे मनः किमेतन्नाभियानामि जानन्नपि महामते यत् प्रेम प्रवणं चित्तं विगुणेष्वपि बन्धुषु
तेषां कृते मे निश्वास दौर्मनस्संजायते करोमि किं जन्ममनस्ते स्वप्रीतिषु निष्ठुरं मार्कण्ड्य उवाच ततस्तौ सहितौ विप्र तं मुनिं समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिव सप्तमः कृत्वा तूतौ यथान्यायं यथार्हं तेन संविदम् उपविष्टौ पदाः कश्चिच्चक्रतुर्वैश्यपार्थिवौ राजुवाच भगवनस्त्वामहं प्रष्टुमिच्छम्येकं वदस्वदत् दुःखाय जन्मे मनस सचित्ताय तदाङ् वीणा मम त्वं मम राज्यस्य राज्यङ्गेष अखिलेष्वपि जानतोऽपि चताग्रस्य किमेतन्मुनिषत्तम अयां च निकृताः पुत्रैर्दारैर्भृत्तैस्तदज्झीतः स्वजनेन च सन्त्यक्त स्तेषु हार्दी तथाप्यति एवमेष तताहं च दावपत्यन्त दुःखितौ दृष्टदोषे विभीषये मम त्वाकृष्टमानसौ तत्केनैतन महाभाग जन्महो ज्ञानिनुरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तुर्विषयगोचरी विषयश्च महाभाग जाति चैवं पृथक् पृथक् दीबन्धः प्राणिनः केचिद्रत्र बन्धस्तथा परे केचिद्दीवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजाः सत्यं किन्तु तेन हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं च तन्मनुष्याणं यत्येषं मृगपक्षिणां मनुष्याणां च यत्येषं तुल्यमन्यत्तथोभयोः ज्ञानी पीषति पश्यैतान् पतगञ्छापचन्तिषु कनमुक्षाद्रीतान् मोहात् विद्यमानानपि क्षुधा मानुषामनुज व्याघ्र साभिलाषाः सुतान् प्रति लोभात् प्रत्युपकाराय न लेते किं न पश्यसि तथापि ममतावर्ते मोहगर्ते निपातिताः महामायाप्रभावेण संसारस्थितिकारीण तन्मात्र विषय कार्यो योग निद्रा जगत्पतेः महामाया हरिश्चैतत्तया सङ्गमुज्यते जगत् ज्ञानिनामपि चेतांसी देवी भगवती हिंसा वदादाकृष्णमोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं जगदेतच्चराचरं सैषा प्रसन्नवरदा नीणां भवति मुक्तये सा विद्या परमा मुक्ते हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी राजवाच भगवन् काहिषा देवी महामायेति जं भवान् ब्रभीति कथमुत्पन्ना सा कर्मा स्याश्च किन्दिज यत्सभावा च सा देवी यत्सरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि तत्तु ब्रह्मविदाङ्वर ऋषिर्वाच नित्यैव सा जगन्मूर्ति स्तया सर्वमिदं ततं तथापि तत् समुत्पत्तिर्बहुधा स्यतां मम दिवानां कर्जसिद्धर्थ माविर्भवती सा यदा उत्पन्नीति तदा लोके सा नित्यप्यभिधीयते योगनिद्राङ् यदा विष्णुर्जगत्ये कारणविक्रीते अस्थिर्य शेषमभजत् कल्पान्ते भगवान् प्रभु तदा द्वावसुरौ घोरौ विख्यातौ मधुकैटभौ विष्णुकर्णामलोद्भूतौ हन्तं ब्रह्माणमुद्गतौ सनाभिकमले विष्णो स्थितब्रह्मा प्रजापतिः दृष्ट्वा तापसुरौ चग्रौ प्रसुप्तं च जनार्दनं
तुष्टावजोगनिद्रांगतां एकाग्रहृदयस्थितः विबोधनार्थाय हरे हरिनेत्रकृतालयं विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारीं निद्रां भगवतीं विष्णु रतुलां तेजस प्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारः सरात्मिका सोधा त्वमक्षरे नित्ये त्रिधामत्रादिमिका स्थिता अर्धमत्रा स्थिता नित्या जनुचर्या विशेषतः त्वामेव सा त्वं सवित्री त्वं देवी जननी परा त्वायैव धर्यते सर्वं त्वायैतत्सृज्यते जगत् त्वायैतत्पाल्यते देवी त्वमस्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपन्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महाशृणीति महामोहा च भवती महादेवी महाशुरी प्रकृतिस्तञ्च सर्वस्य गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वां श्रीस्त्वामीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बुधलक्षणा लज्जा पुष्टिस्तथा तुष्टि त्वां शान्तिः शान्तिरेव च खड्गिनी शूलिनी घोरा गोदिनी चक्रिणी तथा शङ्खिनी चापिनी बाण भुशुण्डी परिधायुधा सौम्या सौम्यतरा शेष सौम्यभ्यस्तती सुन्दरी परापराणं परमा त्वामेव परमेश्वरी यच्च किञ्चित् कचिद् वस्तु सदसद्वाखीलात्मिके तस्या सर्वस्यया शक्तिः सा त्वं किंस्ति अशेतदा जया त्वया जगत्स्रष्टा जगत्पातत्ति जो जगत् सोऽपि निद्रावशगनीतः तस्त्वां स्तोतुमिहेश्वरः विष्णुः शरीरग्रहण महमीशान एव च कारितस्ते जततस्त्वं स्तोतुं शक्तिमान् भवेत् सा त्वामित्थं प्रभावै स्वैरुदारैर्देवी संस्तुता मोहयैदौ दुराधर्षा वसुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नियतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महाशुरौ ऋषिर्वाच एवं स्तुता तदा देवी तामसी तत्र वेधसा विष्णोः प्रबोधोनर्थाय निहन्तु मधुकैटभौ नित्रास्य नाशिका बाहु हृदयेभ्यस्ततो रसः निर्गम्य दर्शनेतस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथ त्वया मुक्तो जनार्दनः एकार्णवे हि शयनः ततः सददृशे चतौ मधुकैटभौ दुरात्माना वतीवीर्यपराक्रमौ क्रोधरक्तक्षणावत्तं ब्रह्माणं जनितदमौ समुत्थाय ततस्तभ्यं जुजुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः तावप्यतिबलनमत्तौ महामायाविमोहितौ उक्तवन्तौ वरस्मत्तौ वियतामीति केशवम् भगवानुवाच भवेतामद्यमे तुष्टौ मम वध्याबुभावपि किमन्येन वरेणात्र एतावद्धिवृतं मम ऋषिरुवाच वञ्चितभ्यामिति तदा सर्वमापोमयं जगत् विलक्ष्यतभ्यं गदितो भगवान् कमलेक्षणः
प्रीतौषस्तवयुद्धेन श्लाघ्यस्त्वं मृत्युरावयो अवाङ्गजहीनजत्रर्वि सलीलेनापरिप्लुता। ऋषिर्वाच तदित्युक्त्वा भगवता शङ्खचक्रतराभ्रीता कृत्वा चक्रेण वैच्छिन्ने जघने शिरसीतयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या दिव्यास्तु भूयः श्रेणु वदामि ते। इति मार्कण्डेयपुराणे सावर्णिकमन्वन्तरे देवी माहात्म्ये मधुकैटभवधः। ऋषिरुवाच दिवाशूरमभुद्युद्धं पूर्णमवदशतं पुरा महिषे शूराणामधीते देवानञ्च पुरन्दरे तत्राशूरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलं देवानिन्द्रभुवन महिषासुराः। ततः पराजिता देवाः पद्मजोनिं प्रजापतिं पुरस्कृत्य ततास्तत्र जत्रेश गरुड़ध्वजौ यथावृत्तं तयोस्तद्वन् महिषासुरचेष्टितं त्रिदशा कथयामाशुर्दिवाभिभवविस्तरं सूर्येन्द्रन्यनिलेन्दूनं यमस्य वरुणस्य च अन्यसञ्चाधिकारांश स्वयमेवाधितिष्ठति। स्वर्गानीराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथामत्या महिषेण दुरात्मना। एतद्वः कथितं सर्वमवरारिविचेष्टितं शरणञ्च प्रपन्नः स्मो बधस्तस्य विचिन्त्यताम् इत्थं निशम्य देवानं वचांसि मधुसूदनः चकारकोपं शम्भुश्च भृगुटीकुटिलाननौ। ततोऽतीकपूर्णस्य चक्रीणो वदनत्ततः निश्चक्राम महत्तेजो ब्रह्मणः शङ्करस्य च अन्येषाञ्चैव देवानां सक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैत्यं समगच्छत। अतीव तेजसः कूटं जलन्तमिव पर्वतम् ददृशुस्तेषुरास्तत्र ज्वालाव्यप्त्यधिगन्तरम् अतूलं तत्र तत्तेजः सर्वदेवशरीरजम् एकस्थं तदभुन्नारी व्याप्तलोकत्रयं तीशा जदभुच्छां भवं तेज स्तेनाजायत तन्मुखं जम्येन चाभवन् केशा बाहवो विष्णुतेजसा। सौमेन स्तनयोर्युग्मं मद्धं चैन्द्रेण चाभवत् वारुणेण च जङ्घारु नीतं वस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्यर्कतेजसा वशूनं च कराङ्गुल्यः कौबेरेण च नाशिका। अस्यास्तु दन्ताः सम्भूताः प्राजापत्येन तेजसा नयन त्रीतयङ्गजज्ञे तथा पावकतेजसा भ्रुवौ च सन्धयोस्तेजः श्रवणावनिलस्य च अन्येषाञ्चैव देवानां सम्भवास्तेजसां शिवा। ततः समस्तदेवानां तेजोराशिसमुद्भवं तां विलक्यमुदं प्रापुरमुरामहिषार्दिताः शूलं शूलाद्विनिष्कृष्य ददौ तस्यै विनाकध्रे चक्राञ्च दत्तवान् कृष्णः समुत्पद्य स चक्रतः शङ्खञ्च वरुणः शक्तिं ददौ तस्यै हूदासनः। मारुतो दत्तवांश्चापं बाणपूर्णे तथेषुधि वज्रमिन्द्रः समुत्पद्यः पुलिशादमराधीपः ददौ तस्यै सहस्राक्षो घण्टामयिरावदद्गजत्
कालदण्डाज्यमोदण्डन् पाशञ्चम्बुपतिर् ददौ प्रजापतिशक्षमालं ददौ ब्रह्मातमण्डलं समस्तरोमकूपेषु निजरश्मिन् दिवाकरः कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलं क्षीरदश्चामलंहार मजरे च ततम्बरे चूडामणिं तथा दिव्यं कुण्डलीकटकानि च अर्धचन्द्रं तथा शुभ्रं केवान् सर्ववाहुषु नूपुरौ विमलौ तद्वत् ग्रैर्याकमनुत्तमम् अङ्गुरीयकरत्नानि समस्तस्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुञ्चाति निर्मलम् अस्त्राणि अनेकरूपाणि तथाभेद्यं च दंशनम् अम्लानपङ्कजमालं क्षीरशूरशी चापरम् अददज्जलधिस्तस्यै पङ्कजं चाति शोभनम् हीमवानवाहनं सिंहं रत्नानि विविधानि च ददावशून्यं शूरया पानपत्रं धनाधीवः शेषश्च सर्वनागेषु महामणिविभूषितं नागहारं ददौ तस्मै धत्ते यः पृथिवीमिमम् अन्यैरपि शूरैर्देवी भूषणैरायुधैस्तथा सम्मानितानादच्चै षट्हासनमुहुर्मुहुः तस्यानादेन घोरेण कृत्स्नमापूरितनलभाः अमायताति महता प्रतिशब्दो महानभूत् चुक्षुभूषकलालोकाः समुद्राश्च च कम्पीरे चचालवसुधा चेलुः सकलाश्च महीधराः जयेति देवाश्च मुदातामूचुः सिंहवाहिनीं दुष्टुगुर्मुनयश्चैनं भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संशुद्धं त्रैलक्यममरारयः सन्नद्धाखिलसैनास्ते समुत्तस्थूर्दायुधा अः किमेतदिति क्रोधा गाभाष्य महिषासुराः अभ्यधावततनशब्द मशेषैरसुरैर्वृताः सा ददर्श ततो देवीं व्याप्तलोकत्रयान्तीशा पादक्रन्त्यानदभुवन् कीरिटल्लीखिदम्बरं शोभिताशेषपातालं धनुर्यानिश्चनेनदं दीशो भुजसहस्रेण समन्ताद्व्याप्य संस्थितां ततः प्रवृणे युद्धं तया दिव्यासूरद्दिशां शस्त्रास्त्रैर्बहुधामुक्तै रादिपीतदिगन्तरं महिषासुरसेनानि चिक्षुरख्यो महाशूरः जिजूधे चामरश्चन्यै चतुरङ्गबलान्विताः रथानामजितैः सर्वी रुद्रख्यो महाशूरः अयुध्यताजुतानञ्च सहस्रेण महाहनुः पञ्चाशद्भिश्च निजितै रशिलो मा महाशुरः अजूतानं शतैशर्भिर्वस्कलो जुजुधेरणे गजवारी सहस्रौ भैरणैकैः परिवारिताः युतो रथानं कुट्या च युद्धे तस्मिन्न युध्यत लक्षजुतानं च पञ्चाशद्भिरथाजुतैः जिजूधे संयुगे तत्र रथानं परिवारितः अन्ये च तत्राजूदशु रथनागहयैवृताः जिजूधे संयुगे दिव्या सह तत्र महाशुराः कोटिकोटिसहस्रैस्तृ रथानं दन्तिनं तथा हयानं च वृतो युद्धे तत्राभुन्महिषासुरः तमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा
जुजुधु संग जुगे दिव्या हड़गई परशुपट्टिशई केचिच्चाचिक्षिपुशक्ति केचित्पाशनस्तथा परे दिवीं खड़ग प्रहारयस्तु तेतां हन्तुं प्रचक्रमुः सापी देवी ततस्तानि शस्त्राणि अस्त्राणि चण्डिका लीलयैव प्रतिच्छेद निजशस्त्रास्त्रवर्षीणि अनायस्तानना देवी स्तूयमाना शूरर्षिभिः मुमुचाशूरदेहेषु शस्त्राणि अस्त्राणि चेश्वरी सोऽपि क्रुद्धो धृतशटो दिव्या वाहन केशरी चचाराशुरसैन्येषु वने श्रीवहुदासनः निःशासानमुचजनश्च युद्धमानारणेऽम्बिका त एव सद्यः सम्भूता गणः शतसहस्रशः जुजुधुस्ते परशुभिर्भिन्निपालाशुपट्टिशै नाशयन्त सुरगणान् देवी शत्रूपवृंहिताः अबाधयन्त बलहान् गणाः शङ्खांस्तथा परे मृदङ्गंश्च तथैवन्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन कदया शक्तिवृष्टिभिः खड़गादिभिश्च शतशो निजघान महाशुरान् पातयामास चैवन्यान् घण्टाश्रन विमोहितान् असुरान् भूमिपाशेन बद्धाचन्नान् दर्शत इचिद्विधा कृतास्तीक्ष्णै खड्गपातैस्तथा परे विपथीतानिपातेन गदया भूविशेरते विमूश्च केचिद्रूधिरं मुशलेन भृशंहताः केचिन्निपातिता भूमौ भिन्नाः शूलेन वक्षसि निरन्तराः षडौघेन कृताः केचिद्राणाजिरे सेनानुकारीणः प्राणान् मुमुचिस्त्रीदशार्दनाः ईशाञ्चिद्बाहवश्छिन्ना छिन्नग्रीवस्तथा परे शिरांशीपेतुरन्येषा मन्ये मध्ये विदारिताः विच्छिन्ना जङ्घास्तपरे पेतुरुर्वन्महाशुराः एकभक्षीचरणाः केचिद्दिव्यादिधाकृताः छिन्नेऽपि चन्ये शिरसि पतिताः पुनरुत्थिताः कबन्धा जुजुधुर्दिव्या गृहीतपरमायुधा नन्वीतुश्चापरे तत्र युद्धे तुर्यलयाश्रिताः कबन्धाश्छिन्नशिरसः खड्गशकृष्टिपाणयः तिष्ठतिष्ठेति भाषन्तो देवी मन्ये महाशूराः पातीतैरथनागाश्वै रसूरैश्च वसुन्धरा अगम्याशा भवत्तत्र यत्राभूत्स महाराणः शोणितौघामहानद्याः सद्यस्तत्र वीशुश्रुवोः मध्ये चाशुरसैन्यस्य वाराणासूरवाजिनं क्षणेनातन्महासैन्यम् असूराणाङ्कतम्बिका निन्ने क्षयं यथा वह्नि स्त्रीर्णदारुमहाचयं स च सिंहमहानाद मुत्स्रीजं धूतकेशरः शरीरेभ्यो मरारीणा मसूनीव विचिन्वति दिव्यागणैश्च तैस्तत्र कृतं युद्धं तथा शूरैः यथैषां तुतुशुर्देवाः पुष्पवृष्टिमुचो दिविः इति मार्कण्डेयपुराणे सावरणीकिमन्वन्तरे देवी माहात्म्ये महिषासुरसैन्यवधः।
श्रीशीरुवाच निहन्यमानं तत्सैन्य मवलक्य महाशूरः सेनानीश्चिक्ष्व कोपात् जजौ जद्धूमथाम्बिकां स देवीं सरवर्षेण ववर्ष समरे शूरः यथा मेरुगिरेः श्रृङ्गं तोयवत्सेण तोयदः तस्या चित्वा ततो देवी लीलयैव षडक्करान् जघान पूर्वगान बाणयुज्यं तारं चैव वाजिनं चिच्छेदा च धनुः सद्यो ध्वजं चातिशमुच्छ्रितं विद्याध चैव गत्रेषु छिन्नधम्मानुमाशु वै स्वा छिन्नधम्माविरथो हताश्वहतसारथिः अभ्यधावततां देवीं खड्गचर्मोधरशूरः सिंहमाहत्या खड्गेन तीक्ष्णधारेण मूर्धनि आजघानभुजे शव्ये देवीमप्रतिवेगवान् तस्याः खड्गो भुजमप्राप्य पफालनृपनन्दन ततो जग्राहशूलंशो कोपादरुणलोचनः चिक्षेप च ततस्तत्तु भद्रकल्याण महाशूरः जज्ज्वल्यमानं तेजोभिः रविबिन्द्रमिवाम्बरात् दृष्ट्वा तदापतच्छूलं देवी शूलममुञ्चत तच्छूलं शतधातेन नीतं सच महाशूरः हते तस्मिन् महावीर्ये महिषस्य चौपदौ आजगामगजारूढः चामरस्त्रीदशार्दनः सोऽभिशक्तिं मुमोचाथ देव्यास्तामम्बिकाद्रूतं हुङ्काराभिहतां भूमौ पातयामाश निष्प्रभां भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरः शूलं बाणैस्तदपि शच्छिनत् ततः सिंहः समुत्पत्य गजकुम्भान्तरस्थितः बाहूयुद्धेन जुजुधे तेन चैस्त्रीदशारीणा युध्यमानौ ततस्तौ तु तस्मन्नागान् महिङ्गतौ जुजुधातेति सङ्गरब्धौ प्रहारैरति दारुणै तत वेगात् खमुत्पत्य नीपत्य च मृगारिणा करप्रहारेण शीरश्चामरश्च पृथक् कृतम् उदग्रश्चरणे दिव्या शीलावृक्षादिभिर्हतः दन्तमुष्टितलैश्चैव परालश्च निपातितः देवी क्रुद्धा गदापातैश्चूर्णयामाश च धतं बाष्कलनभिन्दिबालेन बाणैस्तम्रं तथान्धकम् उग्राश्यामुग्रवीर्यं च तथैव च महाहनुं त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी विडालश्याशिनाकायात् पातयामाश वैशिराः दुर्धरं दुर्मुखं चोहौ शरैर्नील्ये जमक्षयम् एवं संशीयमाणे तु श्वासैन्ये महिषासुराः महिषेण स्वरूपेण प्राशयामाश तङ्गणान् तांश्चित्तुण्डप्रहारेण सुरक्षेवैस्तथावरान् लङ्गुलतान्तश्चन्यन् शृङ्गभ्यं च विदारितान् वेगिन कांश्चिदपरान् नादेन भ्रमणेन च निःश्वासपवनेनन्यान् पातयामाश भूतले निपात्यप्रमथानीक मध्यधावकशोऽसुरः सिंहं हन्तुं महादेव्याः कोपञ्चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्यः सुरक्षूणमहीतलः सिंहाभ्यां पर्वतानुच्चांश्चिक्षेप च ममाद च
वेगभ्रमण विक्षुन्ना महीतश्यावशीर्जत लांगुलेना हतश्चाभि प्लावयामास सर्वतः धूतशृङ्गविहिन्नश्च खण्डखण्डनिजयुर्धनाः श्वासानीलास्तः सदसो निवेतुर्नभसोचलाः इति क्रोधसमद्घात मापदन्तं महासुतं दृष्ट्वा सा चण्डिका कोपं तद्वधाय तदाकरोत् सा क्षिप्त्वा तस्य वैपाशं तं बबन्ध महासुरं तत्याज महिषनरूपं सोऽपि बद्धो महामृधे ततः सिंहो भवत्सद्य यावत्तस्यम्बिकाशिरः क्षीणत्ति तावत् पुरुषः खड्गपाणिरदिश्यत तत एवाशु पुरुषं देवी चिच्छेदसायकैः तं खड्गचर्मणा सद्धं ततः शोभुन्महागजः करेण च महासिंहं तं जगत्स जगर्य च कश्चदस्तु करं देवी खड्गेन निरकृन्तत ततो महाशूरो भूयो माहीषर्वपुरा स्थितः तथैव शोभयामास त्रैलक्यं सचराचरं ततः क्रुद्धा जगन्माता चण्डिकापानमुत्तमं पपौ पुनः पुनश्चैव जहासारूढालोचना ननर्द चाशूरः सोऽपि बलवीर्यमदद्धतः विषाणाभ्यं च चिक्षेव चण्डिकान् प्रतिभूधरान् सा च बाणरहितानस्तेन चूर्णयन्ति शरत्करै वाचतनमदद्धूत मुखो राजाकुलक्षणं देव्युवाच गज्ज गज्ज क्षणनमूढ मधु यावत् पिबाम्यहं मया त्रैहदत्रैव गज्जिष्यत्याशु देवताः ऋषीरुवाच एवमुक्त्वा समुत्पद्य सारूढातं महाशुरं पारिणाक्रम्य कण्ठे च शूलिनैन्यामकारयत् ततः सोऽपि पदाक्रान्त त्वया निजमुखात् ततः अर्धनिष्क्रान्त एवापि दिव्याविर्येण संवृतः अर्धनिष्क्रान्त एवासौ युद्धमानो महासुरः तया महाशिना दिव्या शिरश्चित्त्वा निपातितः ततो हाहाकृतं सर्वं दैत्यसैन्यं ननाशतत् प्रहर्षं च परं जगमुः सकला देवतागणाः तुष्टुपुष्पांशुरा देवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो नन्मृतुश्चप्सरोगणाः इति मार्कण्डेयपुराणे सावर्णिके मन्वन्तरि देवी माहात्म्ये महिषासुरो वधः। ऋषिरुवाच सक्रादयः सुरगणानि हतीति विरुजे तस्मिन् दुरात्मनि सुरादिबली च दिव्या तां तुष्टुगोः प्रणतीनम्रशीरधरंसा बग्भी प्रहर्षपुलकौतुकमुचारुदेहाः दिव्याजया तदमिदं जगदात्मशक्त्या निःशेषदेवगणाशक्तिसमूहमुत्या तामम्बिकामखिलदेवमहर्षिपूज्यं भक्तानताः स्मा विदधातु शुभाविशानः यस्याः प्रभावमतुलं भगवान् नन्तु ब्रह्माहरश्च नहि वक्तुमलङ्गबलं च सा चैणिकाखिलजगत्परिपालनाय नाशाय चाशुभभयश्रमतिं करतु जाश्रिः स्वयं सुकृतिनां भवनिष्वलक्ष्मी पापद्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सदङ्कुलजनप्रभवश्च लज्जा
तां त्वां नतः स्म परिपालय देवी विश्वम्। किं वर्णयाम तव रूपमचिन्तमेतत् किञ्चातिबीजमसुरक्षयकारि भूरि किञ्चाहवेषु चरितानि तवातिजानि सर्वेषु देव्यसुरदेवगणादिकेषु हेतुः समस्तजगतां त्रिगुणाविदोषैर्न ज्ञायसे हरिहरादिभिरप्यपार सर्वाश्रयाखिलमिदं जगदंशभूत मव्याकृता हि परमा प्रकृतिस्त्वमद्या यस्याः समस्तसुरता समुदीराणेन तृप्तिं प्रयाति सकलेषु मखेषु देवि स्वाहा शिवै पितृगणस्य च तृप्तिहेतुरुच्चार्यसे तमत एव जनैः सदा च या मुक्तिहेतुरविचिन्त्य महाव्रता च अभ्यास्यसे शुनियतेन्द्रियदत्तसारैः मोक्षार्थीभिर्मुनिभिरस्तसमस्तदोषैर्विद्याशीषा भगवती परमा हि देवी सवदातिमीका सुविमलर्जजूषन्निधान मुद्गीतरम्य पदपाठपदञ्च शमनं देवीत्रयी भगवती भवभावनाय वत्ता च सर्वजगतां परमार्तिहन्त्री निधासि देवि विदिताखिलशस्त्रसारा दुर्गासि दुर्गभवसागर नौरसङ्गा श्रीकैटभारी हृदयैककृताधिवासा गौरी तमेव शशिमौलिकृतप्रतिष्ठा ईषत्सहासममलं परिपूर्णचन्द्र बिम्बानुकारिकनकोत्तमकान्तिकान्तम् अत्यद्भूतं प्रहृतमब्दरूषा तथापि वक्त्रं वीरज्ञ सहसा महिषासुरेण दृष्ट्वा तु देवी कुपितं भ्रिकुटिकरालमुद्गच्छशङ्कसद्विषज्जविजन्मसद्गाः प्राणान् मुमुच महिषस्तदतीव चित्रं कुल्जिह्वते हि कुपितन्तकदर्शनेन देवी प्रसीद परमभवती भवाय सद्यो विनाशय शिकोपबोधीकुलानि विज्ञातमेदधूनैव चतस्तमेतन्नीतं बलान् सुविपुलं महिषासुरश्च ते सम्मता जनपदेषु धनानि तेषां तेषां यशंसि न च सीदति धर्मवर्गः धन्यास्तेव निभृतात्मजभृत्यदारा येषां सदा भूदयदा भवति प्रसन्ना धर्माणि देवि सकलानि सदैव कर्माणि अत्यवृतः प्रतिदिनं सुकृती करोति स्वर्गं प्रयाति च ततो भवति प्रसादाल्लोकत्रयेऽपि फलदा ननु देवि तेन दुर्गे स्मृता हर्षभीतिमशेषजन्तुः स्वस्थैः स्मृता मतीमतीव शुभां ददाशि दारिद्र्यदुःखभयहारिणीका तदन्या सर्वोपकारकरणाय सदार्द्रचित्ता एभिर्हतैर्जगदुपैति सुखं धतैते कुर्वन्तु नाम नरकाय चिराय पापं सङ्ग्रामं मृत्युमधीगं मदीवं प्रयन्तु मत्वेति नूनमहितान् विनिहंसि देवि दृष्ट्वैव किन्न भवति प्रगरति भस्म सर्वासूरा नरीषु यत् प्रहीणोषि शस्त्रं लोकान् प्रयन्तूरिपपीः शस्त्रपूता इत्थं मोतिर्भवति तिष्ठति तेति शद्धि खड्गप्रभानिकरविस्फुराणैस्तथोग्रै शूलग्रकान्तीनिवाहेन त्रिशोऽसुराणां जन्नागता विलयमंशुमदिन्दुखण्डयोग्याननं तव विलोकयतां तदेतत्
दुर्वृत्तावृत्त समानम तव देवी शीलम रूपं तथैत विचिन्त मतुल्यमन्नै वीर्यञ्च हन्त्री भीत देव पराक्रमाणं वैरिष्यभिः प्रकटितैव दयात्तयेत्थं केनोपमा भवतु तस्य पराक्रमस्य रूपं च शत्रु भयो कार्यतिहारि कुत्र चित्ते कृपा समर निष्ठुरता च दृष्टा तज्येव देवि वरदे भुवनत्रयेऽपि त्रैलक्यमेतदखिलं रिपूनाशनेन प्रातं त्वया समरमुद्धरिति विहत्वा नीता दीवं रिपुगणा भयमप्यपस्तमस्माकमुन्मदसुरारीभवं नमस्ते शूलेन पाहि नो देवी पाहि खड्गेन चम्बिके घण्टाशनेन न पाहि चापज्जानिशनेन च प्रत्यां रक्ष प्रतीक्षं च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यान्तधेश्वरी सौम्यानि जानि रूपाणि त्रैलक्ये विचरन्ति ते जानी चत्यर्थ घोराणि त्वयि रक्षस्मंस्तथा भुवं खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करापल्लवसङ्गीनि तैरसमान् रक्ष शरवदाः ऋषीरुवाच एवं स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनद्भवै अर्चिता जगतां धात्री तथा गन्धानुलेपनै भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता प्राह प्रसादसुमुखी समस्तान् प्रणतान् सुरान् देव्युवाच दियताङ्गत्रिदशस्सर्वे यदस्मत्तोऽभिवाञ्छितम् ददाम्यहमतिप्रीत्या स्तवैरेभिषुपूजिता देवाऊचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यति जदयं निहतः शत्रुरस्माकं महिषासुरः यदि वापि वरुदि अस्त्यास्माकं महेश्वरी संस्मृता संस्मृतात्तन्नो हिंसेथा परमापदः यश्च मर्त्यः स्तवैरेभि स्त्वांस्तस्यत्यमलानने तस्यावित्तद्धिविभवैर्धनुदारादिसम्पदं वृद्धैष्मत्प्रसन्नत्वं भवेथा सर्वदम्बिके ऋषिर्वाच इति प्रसादिता देवैर्जगद्भक्ते तदद्मनः तदेत्युक्त्वा भद्रकाली बभुवन्तर्हृदा नृप इत्येतत् कथितं भूप सम्भूताशा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी पुनाश्च गौरी देहाशा समुद्भूता यथा भवत् बधाय दुष्टदैत्यानां तथा शुम्भनि शुम्भयो रक्षणाय च लोकानां देवानामुपकारिणि तस्तृणुष मयाख्यातं यथावत् कथयामि ते इति मार्कण्डेयपुराणे सावर्णीति मन्वन्तरि देवी माहात्म्ये सकृतादिकृतदेवी स्तुतिः। ऋषिरुवाच पुरा शुम्भनिशुम्भभ्यामसूरभ्यां शचीपतेः त्रैलक्यं जग्रभागश्च हीतामोदबलश्रयात् तावेव सूर्यतां तद्वदधिकारं तथैलवं कौबेरमथजम्यं च चक्राते वरुणस्य च तदेव पवनर्धिं च चक्रतुर्बह्निकर्म च
ततदेवा विनिर्धूता भ्रष्टराज्याः पराजिताः हिताधिकारस्त्रिदशस्तभ्यां सर्वे निराकृताः महाशूराभ्यां तान् देवीं संस्मरन्त्यपराजितम् तयास्माकं वरो दत्तो यथापत्सु स्मृताखिलाः भवतां नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिं देवा हीमवन्तं नगेश्वरं जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतिष्ठुः देवाऊचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रदित्यै भद्रायै नियतः प्रणतास्मतं रौद्रायै नमो नित्यायै गौर्यै धत्र्यै नमो नमः ज्योत्स्नायै चेन्नरूपिण्यै सुखायै सततं नमः कल्याण्यै प्रणतावृद्ध्यै सिद्ध्यै कुर्मो नमो नमः नैरित्यै भूभृदाङ्गलक्ष्मै सर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नदास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु सुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता
नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः। चितिरूपेण या कृष्णम् एतद्व्याप्यस्थिता जगत् नमस्तस्यै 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 नमो नमः। स्तुतासूरैः पूर्वमभीष्टसंश्रयात् तथा सूरेन्द्रेण दीनेषु सेविता करतु सा नः शुभो हेतुरीश्वरी शुभानि भद्राणि अभिहन्तु चापदः। या सम्प्रतं चद्धत दैत्यतापीतैरस्माभिरीशा च शूरैर्नमस्यते। या च स्मृता तत्क्षणमिव हन्तीनः सर्वापदभक्ति दीनम्रमूर्तिः। ऋषिरुवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याजयौतो ये जह्नव्या नृपनन्दना साब्रवित्तां सुरां शुभ्रुर्भवद्भिः स्तीयतित्रका शरीरकोशतश्चर्ष्याः समुद्भूताव्रविच्छीवा स्तत्रं ममैतत्क्रियते शुम्भदैत्यनिराकृतै देवै समेतै समरे निशुम्भेन पराजितै शरीरकोशाद्यत्तस्या पार्वत्या निःश्रीतम्बिका कौशिकीति समस्तेषु ततलोकेषु गीयते। तस्यां विनिर्गतायां तु कृष्णाभूत् सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया ततम्बीकं परं रूपं बिभ्राणं सुमनोहरं ददार्श चण्डमुण्डश्च भित्तौ शुम्भनी शुम्भयो तभ्यां शुम्भाय चख्याता अतीव सुमनोहरा कव्यास्ते स्त्रीमहाराज भाषयन्ती हिमाचलं नैव तादृक्कचिद्रूपं दृष्टं केनोचिदुत्तमं जयतां कव्यशौ देवी गृह्यतं चाशुरेश्वर स्त्रीरत्नमधिचर्वङ्गी द्योतयन्ती दिशास्तिशा सा तु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हति। जानी रत्नानि मणयो गजस्वादीनि वै प्रभो त्रैलक्ये तु समस्तानि सम्प्रतान्न भान्ति ते गृहे। ऐरावतः समानीतु गजरत्नं पुरन्दरात्
परिजाततरुश्चायन् तथैव चैश्रवाहयः विमानं हंससंयुक्तम् एतत् तिष्ठति तेऽङ्गने रत्नभूतमिहानीतं यदाशीर्विदेधसद्भुतं निधीरेश महापद्मः समानीतधनेश्वरात् किञ्जालकीनिङ्गदौचाब्धिर्मालामम्लानपङ्कजं छत्रन्ते वारुणञ्जेः काञ्चनस्रवितिष्ठति तथायं श्यन्दनोऽवरु यः पुराशीत् प्रजापति मृत्तरूतिक्रान्तिदा नाम शक्तिरीशत्वयाधीता पाशः सलिलरज्जस्य भ्रातुस्तव परिग्रहे निशुम्भस्याब्धिजाताश्च समस्ता रत्नजातयः बह्नीरपि ददौ तुभ्य मग्निशौचे च वाससि एवं दैत्येन्द्ररत्नानि समस्तन्याहीतानि ते स्त्रीरत्नमेषा कल्याणी त्वयाकस्मान्न गृह्यते ऋषिरुवाच निशम्येति वचः शुम्भः सतदाचण्डमुण्डयोः प्रेषयामाश सुग्रीवं दूतं दिव्या महाशूरम् इति चेति च वक्तव्या सा गत्वा वचनान् मम यथा चभ्येति सम्प्रीत्या तथा कार्यं त्वया लघु स तत्र गत्वा यत्रास्ते शैलदेशेति शोभने सा देवी तं तदप्राह श्लक्ष्णं मधुरया गिरा दूतौवाच देवी दैत्येश्वरः शुम्भ स्त्रैलक्ये परमेश्वरः दूतोऽहं प्रेषितस्तेन त्वत्स्वकाशमिहागतः अव्याहतज्ञः सर्वासु यः सदा देवयोनिषु निर्जिताखिलदैत्यादिः स यदाह श्रेणुस्वदत् मम त्रैलक्यमखिलं मम देवावशानुगाः जग्रभागानहं सर्वा नूपाश्नामि पृथक् पृथक् त्रैलक्ये वररत्नानि मम वश्यान्यशेषतः तथैव गजरत्नानि हृत्वा देवेन्द्रवाहनं क्षीरोदोमथनद्भूतमश्वरत्नं ममामरै उच्चैश्रवशसङ्गं तत् प्रणीपत्या समर्पितं यानि चन्यानि देवेषु गन्धर्वेषु रजेषु च रत्नभूतानि भूतानि तानि मज्येव शोभने स्त्रीरत्नभूतां त्वां देवि लोकमन्यामहे वयं सातमस्मानुपागच्छ यत्रत्नो भुजो वयं मां वाममानुजं वापीनी शुम्भो मुरुविक्रमं भजत्वं चञ्चलापङ्गी रत्नभूताशि वै यतः परमैश्वर्यमतुलं प्राप्स्यसि मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रज ऋषिरुवाच इत्युक्ता सा तदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवती भद्रा ययेदं धार्यते जगत् दिव्युवाच सत्यमुक्तं त्वया नत्र मिथ्या किञ्चित् तयोदितं त्रैलक्याधिपतिः शुम्भो निशुम्भश्चापि तादृशः किन्त्वत्र यत्प्रतिज्ञातं मिथ्या तत्क्रियते कथं श्रूयतामल्पबुद्धित्वात् प्रतिज्ञाया क्रीता पुरा जो मां जयति सङ्ग्रामे जो मे दर्पं बपोहति जो मे प्रतिबलो लोके समे भर्ता भविष्यति तदा गच्छतु शुम्भोत्र निशुम्भो वा महासुरः मां जित्वा किञ्चिरेनत्र
पाणिं गृह्णातु मे लघु दूत उवाच अवलिप्ताशिमैवं त्वं देवी ब्रूहि ममाग्रतः त्रैलक्येकः पुमांस्तिष्ठे दग्रे शुम्भानी शुम्भयो अन्येषामपि दैत्यानां सर्वे देवान् वैजुधि तिष्ठन्ति सम्मुखे देवी किं पुनः स्त्रीतमेकिका इन्द्रात्याः सकला देवा स्तस्थूर्जेषां न संयुगे शुम्भादीनां कथं तेषां स्त्रीप्रजाश्यसि सम्मुखम् सा त्वं गच्छ मयि वक्ता पार्श्वं शुम्भनी शुम्भयो एषाकर्षण निर्धूता गौरवामागमिष्यसि देव्युवाच इवमेतादबली शुम्भो निशुम्भश्चातिनिर्जवान् किं करोमि प्रतिज्ञामि जगनालोचिता पुरा सत्वं गच्छमयोक्तन्ते जगेतत् सर्वमादृतः तदा चक्ष्वाशूरिन्द्राय स च युक्तं करतु यत् इति मार्कण्डीयपुराणे सावर्णीके मन्वन्तरे देवी माहात्म्ये दिव्यादूतसंवादः। ऋषिरुवाच इत्याकर्ण्या वच दिव्याः स दूतमस्स पूरीतः समाचष्ट समागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्य मा कर्ण्या शूरतः स क्रोधप्राह दैत्याना मधीपं धूम्रलोचनम् हे धूम्रलोचनाशु त्वं श्वासेन परिवारितः तामानय बलद्दुष्टं केशाकर्षणाविह्वलं तत्परित्राणरः कश्चित् यदिवत्तिष्ठते परः सहन्तव्यो मरो वापि जक्षो गन्धर्व एव वा। ऋषिरुवाच केनाग्गप्तस्ततः शीघ्रं सदैत्यधूम्रलोचनः ब्रीतः शक्या सहस्राणां असुराणां द्रुतं जजौ सदृष्ट्वा तं ततो देवीं तुहिनाचलसंस्थितां जगादच्चैः प्रजाहीति मूलं शुम्भनी शुम्भयो न चित्प्रीत्याद्य भवति मद्भर्तारमुपैष्यति ततो बलान्नयाम्येष केशाकर्षणविह्वलम् देव्यूवाच दैत्येश्वरेण प्रहीतबलवान् बलसंवृतः बलान्नयसि मामेवं ततः किं ते करोम्यहम्। ऋषिर्वाच इत्युक्तः शुभ्यधावत्ता मसूरधूम्रलोचनः हुङ्कारेणैव तं भस्म स चकारम्बिका ततः अथ क्रुद्धं महासैन्यम् असूराणां तदम्बिकं बवर्षसायकैस्तीक्ष्णैस्तथा शक्तिपरश्वधैः ततो धूतषडः कोपात् कृत्वा नादं शुभैरवम् अपातशूरसेनायं सिंहदेव्याः स्ववाहनः कांश्चित्करप्रहारेण दैत्यनाश्येन चापरान् आक्रन्त्या चाधरेणान्यान् जघानशूमहाशुरन् केषाञ्चित् पाटयामास नखैकष्ठानि केसरि तथा तलप्रहारेण शीरं स्वीकृतवान् पृथक् विच्छिन्न बाहु शिरसः कृतास्तेन तथा परे पपौ च रुधिरङ्कुष्ठादन्येषां धूतकेशरः क्षणेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केशरीणा दिव्या पाहनेनातिकोपिना श्रुत्वा तमसुरं दिव्या निहतं धूम्रलोचनं बलाञ्चक्षयितं कृत्स्नं देवी केशरीणा ततः चुकोपदैत्याधिपतिः शुम्भः
प्रस्फुरिताधरः अग्रापयमास चतौ चण्डमुण्डौ महाशुरौ हे चण्ड हे मुण्डमलैर्बहुलै परिवारितौ तत्र गच्छत गत्ता च सा समानीयतां लघु एषा कृष्यबद्धा वा यदीवाह संशयो युधि तदा शेषायुधै सर्वैरशूरैर्विनिहन्यतां तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्धा गृहीत्वा तामथम्बिकाम् इति मार्कण्डेयपुराणे सावरणैके मन्वन्तरे देवी माहात्म्ये शुम्भनि शुम्भशिनानि धूम्रलोचनवधः ऋषिरुवाच आगप्तस्तु ततो दैत्याश्चण्डमूलपुरोगमाः चतुरङ्गबलोपेता जजुरभुद्धतायुधाः गग्रीषुस्ते ततो देवीमीषद्धा सङ्गमवस्थितं सिंहस्योपरिशैलेन्द्र शृङ्गे महति कञ्चने ते दृष्ट्वा तान् समादातु मुद्दमञ्चक्रुरुद्धताः अकृष्टचापाशीधरा तथान्येतत्समीपगाः ततः कोपञ्चकारश्चैरम्बिका तानरीन् प्रति कोपेन च श्यावरणं मुषीवर्णामभूत्तदा भ्रुकुटीकुटिला तस्या ललाटफलकद्रुतं कालीकरालवदनाभिनिष्क्रन्ताशीपाशिनी विचित्रखट्टङ्गधरा नरमाला विभूषणा दीपी चर्म परिधाना शुष्कमंशातिभैरवा अतीविस्तारवदना जिह्वालनभीषणा निमग्ना रक्तनयना नादापूरितदिङ्मुखा सा वेगेनाभिपतिता घातयन्ती महाशुरन् सैन्ये तत्र शुरारीणा मभक्षयत तद्बलं पश्निग्राहङ्कुशग्राही जोधघण्टा समन्वितान् समादायैकहस्तेन मुखे चिक्षेपबाराणान् तथैव जोधन तुरगै रथं सारथिना सह निक्षिप्या वक्त्रे दशनैश्चर्वयत्यतिभैरवम् एकं जग्राहकेशेषु ग्रीवायामथ चापरं पादिनक्रम्या चैवन्या मुरोषन्यामपोथयत् तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथा शुरै मुखेन जग्राहरुषा दशनैर्मथितान्यपि बलिनां तद्बलं सर्वं वसुराणं महात्मनं ममर्दा भक्षय चन्यान्नश्चातारयत् तथा अशिना निहता केचित् केचित् खट्टङ्गतारिताः जगमुर्विनाशमसुरा दन्तग्राभीहतस्तथा क्षणेन तद्बलं सर्वं असुराणं निपातितं दृष्ट्वा चण्डाभिदुद्राव तां कालीमतिभीषणां सर्वर्षैर्महाभीमैर्भीमक्षिं तां महासुराः छादया मासचक्रैश्च मुण्डः क्षिप्रैः सहस्रशः तानि चक्राणि अनेकानि विषमानानि तन्मुखं बभूर्यथार्कबिम्बानि सुबहूनि धनुदरं ततो जहाशातीरुषा भीमं भैरवनादीनि कालीकरालवक्रन्ददुर्दशदशरज्ज्वला उत्थाय च महासिंहं देवी चण्डमधावत गृहीत्वा चस्य केशेषु क्षीरस्तेनाशिनच्छिनत् अथ मुण्डप्यधावत्तं दृष्ट्वा चण्डन निपातितं तमप्यपातयद् भूमौ सा खड्गाभिहतनरुषा हतशेषन ततः सैन्यं दृष्ट्वा चण्डन निपातितं मुण्डं च सुमहावीर्यं
ऋषो भेजे भयादुरं शिराश्चण्डश्च काली च गृहीत्वा मुण्डमेव च प्राह प्रचण्डत्वहास मिश्रामभ्येत्य चण्डिकां मया तवात्र प्रहीतौ चण्डमुण्डौ महापशु युद्धजज्ञे स्वयं शुम्भं निशुम्भं च हनिष्यसि ऋषिरुवाच तावानीतौ ततो दृष्ट्वा चण्डमुण्डौ महाशुडौ उवाच कालिं कल्याणी ललितं चण्डिकावचः जस्माच्चण्डं च मुण्डं च गृहीत्वा त्वमुपागता चामुण्डेति ततो लोके ख्याता देवी भविष्यसि इति मार्कण्डेयपुराणे सावर्णेति मन्मन्तरदेवी महात्म्ये चण्डमुण्डवधः। ऋषिरुवाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षतीयेष्वासूरेश्वरः ततः उपपराधीना चेताः शुम्भप्रतापवान् उद्योगन् सर्वसैन्यानां दैत्यानामादिदेशः अद्दा सर्वबलैर्दैत्याः सरसीतिरुदायुधा कम्बूनां चतुरशीतिनिर्जान्तुषा बलैर्वृताः कोटिविरजाणि पञ्चाशदशूराणाङ्कुलानि वै शतङ्कूलानि धूम्राणं निर्गच्छन्तु ममाग्रया कालकादौर्हिता मौर्यः कालकेयस्तथा शूराः युद्धाय सज्जा निर्जान्तु अग्रया त्वदिता मम इत्तद्गप्याशुरपति शुम्भभैरवशासनः निर्जगाम महासैन्या सहस्रैर्बहुभिवृतः आयातन चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणं जश्यनैपूरयामाश धरणी गगनान्तरं ततः सिंहो महानाद मतीव कृतवान् रेव घण्टाशनेन तन्नादा नम्बिका चोपबृंहयत् धनुर्या सिंहघण्टानन् सबदा पूरितदिनमुखा निनादैर्भीषणै काली जिज्ञे विस्तारितानना त्वङ्निनादमुपसृत्य दैत्यसैनैश्च दुर्दिशन् देवी सिंहस्तथा काली सरसैः परिवारिताः एतस्मिन्नन्तरे भूप विनाशाय शूरद्दिशां भवायामरसिंहानाम् अतिवीर्यवलान्विताः ब्रह्मेश गुहविष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डितां यजुः यस्य देवस्य यद्रूपं यथाभूषणवाहनं तद्वदेव हीतच्छक्ति रसूरान् जद्धुमामजौ हंसयुक्तविमानग्रे साक्षसूत्रकमण्डलुः आयाता ब्रह्मण शक्तिब्रह्माणि साभिधीयते महेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहीवलया प्रप्ता चन्द्ररेखाविभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना जद्धूमभ्याजजौ दैत्यानम्बिका गुहरूपिणी तथैव वैष्णवी शक्तिर्गरुडपरिसंस्थिता शङ्खचक्रगदाषण्गा खड्गहस्ता भूपाजजौ जज्ञवाराहमतुलं रूपं जा बिभ्रतो हरे शक्तिः सप्याजजौ तत्र वाराहीं बिभ्रतीतनुं नारसिंही नृसिंहस्य बिभ्रती सदृशान् वपुः प्राप्ता तत्र षडक्षेप क्षिप्तनक्षत्रसंहतिः वज्रहस्ता तथैवैन्द्री गजराजपरिस्थिता प्राप्ता सहस्रनयना यथा शत्रुस्तथैव सा
ततः परिव्रीतस्ताभिरीशान देवशक्तिः हन्नन्तामसुराः शीघ्रं मम प्रीत्याः चण्डिकां ततो देवी शरीरत्तु विनिष्क्रन्तातिभीषणा चण्डिका शक्तिरत्तुव्या शीलाशतनिनादिनी सा चाह धूम्रजटिला मीशानमपराजिता दूतत्वं गच्छ भगवन् पार्श्वं शुम्भनि शुम्भयो ब्रूहि शुम्भनि शुम्भञ्च दानवावति गर्वितौ ये चन्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलक्यमिन्द्रलभतन् देवाः सन्तु हविर्भुजः जूयन् प्रयातपातालं ज्योति जीवितुमिच्छत बलावली पादथोचित् भवन्तु युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तु मच्छीबः किशीतेन वः यतो नियुक्तदौत्येन तया दिव्या शिवः स्वयं शिवादूतीति लोकेऽस्मिन् ततः साख्यातिमागता तेऽपि श्रुत्वा वचो दिव्या सर्वाख्यातनमहासुराः अमर्षा पूरिता जगमुर्यतः कत्यायनि स्थिता ततः प्रथममेव अग्रे सरसकृष्टिवृष्टिभिः बभर्षूरुद्धतामर्षा स्तान् देवीमरारयः सा च तान् प्रहितान् बाणान् शूलचक्रपुरस्वधान् चिच्छेदालीलयद्भात धनुर्मुक्तैर्महेषुभि तस्याग्रतस्तथा काली शूलपातविदारितान् हट्टाङ्गप्रथितांश्चारिन् पूर्वती व्याचरत्तदा कमण्डलुजलाक्षेप हतवीर्यान् हतौजसः ब्रह्माणि चाकरच्छत्रुन् येन येनस्य धावति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्याञ्जघान कौमारी तथा शक्त्यातीकोपना ऐन्द्रीकुलिशपातेन सदशो दैत्यदानवाः पेतुर्वीरारिदाः वृद्धन् रुधिरौघप्रवर्षीणः तुण्डप्रभारविद्धस्ता दंष्ट्राड्रक्षतवक्षस वराहमुट्टानपतंश्चक्रेण च विदारिताः नखैर्विदारितांश्चन्यान् भक्षयन्ती महासुरान् नारसिंही च जाराजौ नादापूर्णदिगम्बरा चण्डाट्टहासैरसूराः शिवादित्याभिदूषिताः पेदुः पृथिव्यानपतितान् स्तांश्च खादाथ सा तदा इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वा भूपायैर्विविधैर्नेषुर्देवादिसैनिकाः पलायनपरं दृष्ट्वा दैत्यान् मातृगणार्दितान् जद्धूमभ्याजजौ क्रुद्धो रक्तबीजो महासुराः रक्तबिन्दुर्यदा भूमौ पतत्तस्य शरीरतः समूत्पतति मेदिन्यास्तत्प्रमाणस्तदासुरः जुजुधेश गदा पाणि रिन्द्रशक्त्या महासुरः ततश्चैन्द्रीशा वज्रेण रक्तबीजमतारयत् पुलीशेनाहतस्याशु तस्य शुश्रावशोणितं समुत्तस्थुस्ततो जोधा तद्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जाता स्ताद्वीर्यबलविक्रमाः ते चापि जुजुधुस्तत्र पुरुषा रक्तसम्भवाः समानमात्रीभिरत्तुग्र शस्त्रपातातिभीषणम् पुनश्च वज्रपातेन क्षतामस्य शीरो जदा भवाह रक्तं पुरुषा स्ततो जाताः सहस्रशः वैष्णवी समरे चैनं चक्रेणाभिजघानः गदया ताडयामाश ऐन्द्रीतमसुरेश्वरं वैष्णवीचक्रभिन्नश्च रुधिरस्रावसम्भवै सहस्रशो जगद्व्याप्तं
तत्प्रमाण्यै महासुरै सत्या जघान कौमारी वाराही च तथा शीना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरं स चापी गदया दैत्याः सर्वा एवाहन पृथक् मातृः कोपसमाविष्टो रक्तबीजो महासुरः तस्याः तस्या बहुधा शक्तिशूलादिभिर्भुवि पपादजो वै रक्तौघा स्तेना संक्षतशोऽसुराः तैश्चासुरास्त्रिक्सम्भूतै रसुरैः सकलान् जगत् व्याप्तमाशित्ततो देवा भयो मा जगमरुत्तमम् तान् वीषण्यान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वारा वाचकालिङ्गचामुण्डे विस्तरङ्गवदनं कुरु मत्शस्त्रपादसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दो प्रदिच्छत्वं वक्त्रेणानेन वेगिता भक्षयन्ती चरणे तदुत्पन्नान् महासूरान् एवमेष क्षयं दैत्यः शीर्णरक्तो गमिष्यति भक्षमाणास्त्वया चुग्रा न चोत्पत्सन्ति चापरे इत्युक्त्वा तं ततो देवी शूलिनाभियुघानतं मुखेन काली जगृहे रक्तबीजस्य शोणितं ततो शावाजघानाथ गदया तत्र चण्डिकां न चस्या वेदनं चक्रे गदा पातल्पिकामपि तस्याः तस्या देहात्तु बहु शुश्रावशोणितं यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतिच्छति मुखे समुद्गता जिष्या रक्तपातान् महासुराः तांश्च खादाथ चामुण्डापपौ तस्या च शोणितम् देवी शूलेन वज्रेण बाणैरशीभिरिष्टिभिर्जघानरक्तबीजं तं चामुण्डापीतशोणितं सपपातमहीपृष्ठे शस्त्रसङ्घसमाहतः नीरक्तश्च महीपाल रक्तबीजो महासुराः तदास्ते हर्षमतुल मवापुस्ती दशा नृप तेषां मातृगणो जातु ननर्दाश्रेयमदुद्धतः इति मार्कण्डेयपुराणे सावर्णीति मन्वन्तरि देवि माहात्म्ये रक्तबीजवधः। राजुवाच विचित्रमिदमाख्यातं भगवन् भगवता मम दिव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितं भूयश्छिक्षम्यहं श्रोतुं रक्तबीजनिपादिते चकारशुम्भो यत्कर्म निशुम्भश्चापि कूपनः। ऋषिर्वाच चकारकूपमतुलं रक्तबीजनिपादिते शुम्भाशूरो निशुम्भश्च हतेष्वन्येषु चाहवे हन्यमानं महासैन्यं विलक्यामश्रमूद्वहन् अभ्रधावन्निशुम्भोऽथ मुखयाशूरसेनया तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महाशूराः सन्दष्टौष्ठपुटाः क्रुद्धाः हन्तुं देवीमुपाययोः आजगाम महावीर्यः शुम्भोऽपि सावलैर्व्रीतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः ततो युद्धामतीवासीत् दिव्या शुम्भनिशुम्भयो सरवर्षमतीवोग्रं मेघयोरीमवर्षतोः चिच्छिदास्तं क्षरणस्तभ्यं चण्डिकासु शरत्करै तारयामास चङ्गेषु शस्त्रुभैरुषुरेश्वरौ निशुम्भो निशितं खरगं चर्मचादाय सुप्रभम् अतारयन् मूढ्नि सिंहन् दिव्यबाहनमुत्तमं तारिते बाहन देवी खुरप्रेणाशिमुत्तमं निशुम्भस्याशु चिच्छेद चर्म च पष्टचन्द्रकं छिन्ने चर्वाणि खर्गे च शक्तिं चिक्षेप शोशूरः
तामप्यस्यादिधा चक्रे चक्रेणाभिमुखागताम् उपदभातो निशुम्भोऽथ शूलञ्जग्राह दानवाः आयन्तं मुष्टिपातेन देवी तच्चापचूर्णयत् अविध्याथ गदांशोऽपि चिक्षेप चण्डिकां प्रति सापि देव्या त्रिशूलेन भिन्नाभस्रत्वमागता ततः परशुहस्तं तमायन्तं दैत्यपुङ्गवम् आहत्य देवीबाणोभिः रपातयत भूतले तस्मिन्नीपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातरजतीव सङ्क्रुद्धः प्रजजौहन्तुमम्बिकां सौरथास्थस्तता तुच्चैगृहीत परमायुधै भुजैरष्टाभिरतुलैर्व्याशेषङ्गबभौ नभ त्वमायन्तं समालक्य देवी शङ्खमवादयत् या शब्दं चापि धनुषश्चकारातीव दुःसहं पूरयामास ककुभो निजो घण्टासनेन च समस्तदैत्यासैन्यानं तेजो बाधविधायिना ततः सिंहमहानादैस्त्याजिते भवमहामदै पूरयामास गगनं गाङ्गतथोपदिशो दश ततः काली समुत्पत्त्या गगनं क्षामतारयत् कराभ्यङ्गतन्निनादेन प्राक्ष्वनस्तीतिरोहिताः अत्तट्टहासम शिवं शिवदूती चकारः त्वयि शब्दैरसुरस्त्रेषु शुम्भः कोपं परं जजौ दुरात्मं स्तिष्ठतिष्ठेति व्यजुहारं विका यदा तदा जयेत्यभिहीतं देवैराकाशसंस्थितै शुम्भिनागत्य जाशक्तिर्मुक्तजालातिभीषण आयन्ती बह्नीक्ताभ सामिरस्तामहोल्कया सिंहनादेन शुम्भस्य व्यक्तं लोकत्रयान्तरं निर्घातनिः शनो घोरो जीतवानवमीपते शुम्भमुक्तं क्षरं देवी शुम्भस्तत्प्रणीतं क्षरं चिच्छेदश्वशरैरुग्रै शतशोऽथ सहस्रशः ततः सा चण्डिका क्रुद्धा शूलिनाभिजघानतं स तदाभिहतो भूमौ मूर्च्छितमिपवातः ततो निशुम्भ सम्प्राप्य चेतनामात्मकार्मोकः आजघानशरैर्देवीं कालीं केशरीरं तथा पूनश्च कृत्वा बाहुनामजूतं दनुजेश्वरः चक्रायुधेन दीतिजश्छादयामास चण्डिकां ततो भगवती क्रुद्धा दुर्गा दुर्गतिनाशिनी चिच्छेदचानि चक्राणि स्वशरैशाकांश्च तान् ततो निशुम्भवेगेन गदामादाय चण्डिकाम् अभ्यधावत वह्यन्तुं दैत्यसेनासमावृतः तस्यापतत एवाशु गदाञ्चिच्छेदचण्डिका खर्गेण शितधारेण स च शूलं समाददे शूलहस्तं समायन्तं निशुम्भाममरार्दनं हृदिविव्याघशूलेन वेगाविद्धेन चण्डिका भिन्नस्य तस्य शूलेन हृदयानिःसृतोपरः महाबलो महावीर्य तिष्ठेति पुरुषो वदन् तस्य निष्क्रामतो देवी प्रहस्य शरणवत्ततः शिराश्चिच्छेदखड्गेन ततो शावपतद्भुवि ततः सिंहश्च खादग्र दंष्ट्राक्षूणया शिरोधरान् असुरांस्तांस्तथा काली शिवदूती तथा वरान् कौमारीशक्तिनिर्भिन्नाः केचिन्नेशुर्महाशुराः ब्रह्माणि मन्त्रपूतेन त्वेनन्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्नाः पेतुस्तदा परे वाराहीतुण्डघातेन केचिच्चूर्णीकृता भुवि खण्डखण्डं च चक्रेण
वैष्णव्या दानवाः क्रीडाः वज्रेण चैन्द्रिहस्ताग्र विमुक्तेन तथा वरे केचिद् वीनेश्वरसुराः केचिन्नष्टा महाहवात् भक्षिताश्चापरे काली शिवदूती मृगाधिपै इति मार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये निशुम्भो वधः। ऋषिरुवाच निशुम्भं निहतं दृष्ट्वा भ्रातरं प्राणसम्मितं हन्यमानं बलञ्चैव शुम्भाः क्रुद्धो ब्रवीद्वचः बलावलेपदुष्टित्वं मा दुर्गिगर्वमावह अन्यासं बलमाश्रित्य जिद्धषि जातिमानिनि। देव्युवाच एकैवाहं जगत्यत्र द्वितीया काममापरा पश्यैता दुष्टमज्येव वीषन्त्यो मद्विभूतयः। ततः समस्तस्या दिव्यब्रह्माणि प्रमुखालयं तस्या दिव्यास्तनौ जग्मूरेकैवासीत्तदम्बिका। देव्युवाच अहं विभूत्या बहुभिरिह रूपैर्यदा स्थिता तत्सङ्गृहीतं मयैकैव तिष्ठं न्याजौ स्थिरो भव। ऋषिरुवाच ततः प्रववृते युद्धं दिव्या शुम्भस्य चोभयो पश्यतान् सर्वदेवानां असुराणां च दारुणं सर्वर्षैशितैः शस्त्रैस्तदास्त्रैश्चैव दारुणै तयोर्युद्धमवुद्भूय सर्वलोकाभयङ्करम्। दिव्यान्नस्त्राणि शतशो मुमुचे जान्वथम्बिका बभञ्च तानि दैत्येन्द्र स्तत्प्रतिघातकर्तृभिः मुक्तानि तेन शस्त्राणि दिव्यानि परमेश्वरि बभञ्च लीलयैव ग्रहुङ्कारोच्चारणादिभिः। ततः सरसतैर्देवी मत्स्यादयत शोशुरः सापि तत्कूपिता देवी धनुश्चिच्छेदचेषुभिः छिन्ने धनुषि दैत्येन्द्र तथा शक्तिमथा ददे चिच्छेददेवी चक्रेण तामप्यस्य करस्थितां तथा खड्गमुपादाय सदाचन्द्रं च भानुमत् अभ्यधावत्तदा देवीं दैत्यानामधीपेश्वरः। तस्यापददेवासु खड्गं चिच्छेदचण्डिका धनुर्मुक्तैशितैर्बाणैश्चर्मचर्ककरामलम् हताशः स तदा दैत्यः श्चिन्नधन्वाविशारथी जग्राहमुदगरं घोरमम्बिकानि धनुर्ददः। चिच्छेदापततस्तस्य मुद्गरं निशितैशरैः तथापि सभ्य धावत्तान् मुष्टिमुद्गम्य वेगवान् स्वमुष्टिं पातयामास हृदये दैत्यपुङ्गवः। दिव्यास्तञ्चापि सा देवी तलेनोरस्य तारयत् तलप्रहाराभिहतो निपपातमहीतले स दैत्यराजः सहसा पुनरेव तथोत्थितः। उत्पत्त्या च प्रगृच्छच्चैर्देवीङ्गणमस्थितः तत्रापि सा निराधारा जिजुधे तेन चैणिका निजुद्धं खे तदा दैत्यश्चण्डिका च परस्परम् चक्रतु प्रथमं सिद्धा मुनि विस्मयकारकं ततो निजुद्धं सुचिरं कृत्वा तेनम्बिकासः। उत्पत्य भ्रामयामास चिक्षेपधरणीतले सक्षिप्तो धरणीं प्राप्य मुष्टिमुद्गम्य वेगतः अभ्यधावत दुष्टद्मा चैणिकानिधनिच्छया तमायन्तं ततो देवी सर्वदैत्यजनेश्वरं जगत्यान् पातयामास भित्त्वा शूलेन वक्षसि स्वगताशूपपादर्व्यं देवी शूलाग्रभीक्षत चालयान् सकलां वृद्धिं सद्भिद्दीपं सवर्वदां तदा प्रसन्नमखिलं हते तस्मिन् दुरात्मनि ज
जगत्शास्त्रमती बाप निर्मलञ्चाबभन्नभः उत्पातमेधा शुल्काजि प्रागासंस्ते समनजजुः सरितमार्गवाहिन्न सदासंस्तत्वपातीति ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूवुर्निहते तस्मिन् गन्धर्वाललितं जगुः अवादयंस्तथैवन्ये नन्ऋतुश्चप्सरोगणाः बभूः पूर्ण्या तथा वादाः सुप्रभो भुद्दिवाकरः जज्जलूश्चारणयः सन्ताः शान्तदिग्जनितश्वनः इति श्रीमार्कण्डीयपुराणे सावर्णैके मन्वन्तरे देवि माहात्म्ये शुम्भो वधः। ऋषिरुवाच दिव्याहति तत्र महाशुरेन्द्रचन्द्राः शूरावह्नी पूर्वगमस्तम् प्रत्यायनिं दुष्टुभूरिष्टलम्भाद् विकाशिवक्त्रास्तु विकाशकाशः देवी प्रपन्नार्तिहरे प्रसीद प्रसीद मातर्जगूतु खीलस्य प्रसीद विश्वेश्वरी पाहि विश्वं त्वामीश्वरी देवी चराचरस्य आधारभूता जगतस्त्वामेका महीस्वरूपेण यतः स्थितासि अपाङ्गस्वरूपस्थितयातयैतप्यते कृष्णमलङ्घ्यवीर्ये त्वाङ्गवैष्णवी शक्ति रणन्तविरजा विश्वस्य बीजं परमाशिमाय सम्मोहितं देवी समस्तमेतत् त्वं वै प्रसन्ना भुवि मुक्तिहेतुः विद्याः समस्तस्तव देवि भेदाः स्त्रियाः समस्ता सकला जगत्सु त्वायैकया पूरितमम्बयैतत् का ते स्तुतिः स्तव्यपरापरक्तिः सर्वभूता यदा देवी स्वर्गमुक्तिप्रदायिनी त्वं स्तुता स्तुत एका वा भवन्तु परमक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गावर्गदे देवी नारायणी नमस्तुते कलाकष्ठादिरूपेण परिणामप्रदायिनी विश्वस्योपरतौ शक्ते नारायणी नमस्तुते सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरणी त्र्यम्बके गौरी नारायणी नमस्तुते सृष्टिस्थितिविनाशानं शक्तिभूते सनातनि गुणाश्रये गुणमये नारायणी नमस्तुते शरणागतदीनात् परित्राणपरायणे सर्वस्यार्तिहरे देवि नारायणी नमस्तुते हंसयुक्तविमानस्थे ब्रह्माणि रूपधारिणि कौशाम्भैक्षरिके देवि नारायणी नमस्तुते त्रिशूलचन्द्राहीधरे महावृषभवाहिनि माहेश्वरी स्वरूपेण नारायणी नमस्तुते मयूरकुक्कुटविदे महाशक्तिधरे नघे कौमारी रूपसंस्थाने नारायणी नमस्तुते शङ्खचक्रगदाशृङ्गगृहीत परमायुधे प्रसीद वैष्णवी रूपे नारायणी नमस्तुते गृहीतक्रमहाचक्रे दंष्ट्रधृत वसुन्धरे वराहरूपिणी शिवे नारायणी नमस्तुते नृसिंहरूपेण अग्रेण हन्तुं दैत्यान् कृतद्यमे त्रैलक्यत्राणसहिते नारायणी नमस्तुते किरीटिनी महावज्रे सहस्रनयनज्वले वृत्रप्राणहरे चैन्द्री नारायणी नमस्तुते शिवदूती स्वरूपेण
हरदैत्य महाबले घोर रूपे महारावे नारायणी नमस्तुते दंष्ट्राकरालवदने शिरोमाला विभूषणे चावंडे मुंडवर्धने नारायणी नमस्तुते लक्ष्मी लज्ज महाविद्ये श्रद्धे पुष्टि श्रवे ध्रुवे महारात्री महाविद्ये नारायणी नमस्तुते मेधे सरस्वती वरे भूतिवभ्रवीतामसी नियते त्वं प्रसीदेशे नारायणी नमस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयभ्यस्त्राहीनो देवी दुर्गे देवी नमस्तुते ये दत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कत्यायनि नमस्तुते ज्वालाकरालमत्तुग्रमशेषा शूरशूदनं त्रिशूलं पातु नो भीतेर्भद्रकाली नमस्तुते हीनस्ति दैत्यतेजांसि स्वनीना पूर्यजा जगत् सा घण्टा पातु नो देवी पापेभ्यो नः सूतानिव असूरास्त्रिगवशापङ्क चर्चितस्ते करज्वलः शुभाय खड्ग भवतु चण्डिते त्वाङ्नता वयं रोगानशेषानपहंसि तुष्टा हृष्टातु कामानशकलनभीष्टं त्वामाश्रितानं नो विपन्नराणं त्वामाश्रिताभ्याश्रयतं प्रयन्ति एतत्प्रीतं यत्कदनगतयद्य धर्मद्विषाङ्ग देवी महाशुराणं रूपैरनेकैर्बहुधात्ममूर्तिं कृत्वाम्बिके तत्प्रकटति कन्या विद्याशु शस्त्रेषु विवेकदीपेषु अद्येषु वाक्येषु च कातरन्या मम त्वदत्तेति महन्धकारे बिभ्रामयत्ये तदतीव विश्वं रक्षांसि यत्रोग्रमीशश्च नागा यत्रारयो दस्युबलानि यत्र दावानलो यत्र तथावधि मध्ये तत्र स्थिता त्वं परिवासि विश्वं विश्वेश्वरी त्वं परिवासि विश्वं विश्वात्मिका धारयसीति विश्वं विश्वेशवन्द्या भवती भवन्ति विश्वाश्रयाजि त्वयि भक्तिनम्राः देवी प्रसीद परिपालय नोरिभीतिर्नित्यं यथाशूरवधादधूनैव सद्यः पापानि सर्वजगतञ्च समग्नयाशु उत्पातपाकजनितांश्च महूपसर्गान् प्रणतानं प्रसीद त्वं देवि विश्वातिहारिणि त्रैलक्यवासिनामीव्ये लोकानन्न वरदा भव दिव्युवाच वरदाहं शुरगणाम्बरं जन्मनशिक्षत तं व्रीणुद्धं प्रयच्छामि जगतामूपकारकं देवा ऊचुः सर्वा बाधा प्रशमनं त्रैलक्यस्याखिलेश्वरी एवमेव त्वया कर्यमस्मद्वैरीविनाशनं दिव्युवाच वैवस्वतेऽन्तरे प्राप्ते अष्टाविंशतिमे युगे शुम्भो निशुम्भश्चैवन्या उत्पत्स्येते महाशुरौ नन्दगोपगृहे जाता जशोदागर्भसम्भवा तदस्तौ नाशयिष्यामि विन्ध्याचलनिवासिनी पुनरप्यति रौद्रेण रूपेण पृथिवीतले अवतीर्यहनिष्यामि वैप्रचित्तानस्तु दानवान् भक्षयन्ताश्च तानुग्रान् वैप्रचित्तान् महाशूरान् रक्तदन्ता भविष्यन्ति दारिणी कुसुमोपमाः ततो मान् देवताः स्वर्गे मर्त्यलोके च मानवाः स्तूवन्त्योऽव्याहरिष्यन्ति सततं रक्तदन्तिकम् भूयश्च शतवार्षिक्या मनावृष्टामनम्भसि मुनिभिः संस्तुता भूमौ
संभविष्यं मयोनिजा तदा सतेन नेत्राणां निरीक्षिष्यामि जनमुनिं कीर्तयिष्यन्ति मनुजाः सदा क्षेमीति मां ददाः ततोऽहमखिलं लोक मत्मदेह समुद्भवै भजिष्यामीश्वराः साकै रावृष्टे प्राणधारकै साकं भजीति विख्याति तदा यस्यं महं भुवि तत्रैव च वधिष्यामि दुर्गमाख्यं महासुरं दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति पुनश्चाहं यदा भीमं रूपं कृत्वा हिमाचले रक्षां शिक्षयिष्यामि मुनीनां त्राणकाराणात् तदा मां मुनयः सर्वे स्तस्यन्त्यानमरमूर्तयः भीमादेवीति विख्यातं तन्मे नाम भविष्यति यदा रुणाक्षस्त्रैलक्ये महाबाधां करिष्यति तदाहं भ्रामरणरूपं कृत्वा सङ्ख्येय षट्पदं त्रैलक्यस्य हितार्थाय वधिष्यामि महासुरं भ्रामरीति च मां लोका तदा स्तस्यन्ति सर्वतः इत्थं यदा यदा बाधा दानवत्था भविष्यति तदा तदावधि विजाहं करिष्यम्यदि संशयम् इति मार्कण्डेयपुराणे सावर्णीके मन्वन्तरे देवी माहात्म्ये दिव्यास्तुतिः। दिव्युवाच एभिस्तवैश्च मां नित्यं स्तस्यति यशमाहितः तस्याहं सकलां बाधां समयिष्यम्य संशयं मधुकैटभनाशं च महिषासुरघातनं कीर्तयिष्यन्ति जेतद्वत् वधं शुम्भनिशुम्भयोः अष्टम्यां च चतुर्दश्यां नवम्या चैकचेतसः स्रस्यन्ति चैव ये भक्ता मम माहात्म्यमुत्तमं न तेषां दुष्कृतं किञ्चित् दुष्कृतस्था न चापदः भविष्यति न दारिद्र्यं न चैवेष्टवियोजनं शत्रुतो न भयं तस्य दस्यूतो वानराजतः न शस्त्रा न लटयौघात् कदाचित् सम्भविष्यति तस्मान् ममैतं माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्त्यायमं हि तत् उपसर्गानशेषांस्तु महामारी समुद्भवान् तथा त्रिविधमुत्पातं माहात्म्यन्वसमयेन मम यत्रैतत्पठ्यते सम्मन् नित्यमायतने मम सदा न तद्विमक्ष्यामि सान्निध्यं तत्र मे स्थितं बलिप्रदाने पूजायामग्निकार्ये महोत्सवे सर्वं ममैतच्चरीतम् उच्चार्यं श्राव्यमेव च जानता जानता वापि बलिपूजां तथा कृतां प्रतिक्षिष्यम्यहं प्रीत्या बह्नि होमं तथा क्रीतं शरत्काले महापूजा क्रियते जाच वार्षिकी तस्यां ममैतनमाहात्म्यं श्रुत्वा भक्तिसमन्वितः सर्वा बाधा विनिर्मुक्तो धनधन्यसुतान्वितः मनुष्यमत्प्रसादेन भविष्यति न संशयः श्रुत्वा ममैतनमाहात्म्यं तथा चोत्पत्तयः शुभाः पराक्रमञ्च युद्धेषु जायते निर्भयः पुमान् रीपवः संशयं यान्ति कल्याणञ्चोपपद्यते नन्दते च कुलं पुंसां माहात्म्यं मम श्रीन्वतां शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने गृहपीडासु चुग्रासु माहात्म्यं शृण्वान् मम
उपसर्गाः समयान्ति गुरुः पीडाश्च दारुणा दूषणं च नृभिर्दृष्टं सुष्वग्नमुपजायते बालगृहाभिभूतानां बालानां शान्तिकारकं संघातभेदे च नृणं मैत्रीकरणमुत्तमं दुर्वृत्तानामशेषाणं बलहानिकरं परं रक्षभूतपिशाचानं पठनादेवनाशनं सर्वाङ्गममैतनमाहत्यं मम सन्निधिकारकं पशुपुष्पार्घधूपैश्च गन्धदीपैस्तदत्तमयि विप्राणाङ्गभयमयिर्होमयि प्रोक्षणीयैरहर्निशम् अन्नैश्च विविधैर्भोगैर्प्रदानैर्वत्सरेण जा प्रीतिर्मे क्रियते शश्विन् सकृत् सूचरिते श्रुते श्रुतं हरति पापानि तथारोग्यं प्रयच्छति रक्षां करति भूतेभ्यो जन्मनां कीर्तनं मम युद्धेषु चरितं जन्मे दुष्टदैत्यनिवारणं तस्मिन् श्रुते वैरिक्रीदं भयं पुंसां न जायते जुष्माभिस्तुतयोगश्च याश्च ब्रह्मर्षिभिः कृताः ब्रह्मणा च कृतस्तस्तु प्रयच्छन्ति शुभाङ्गमतिम् आरण्ये प्रान्तरे वापि दावाग्निपरिवारितः दस्युभिर्वावृतः सुन्ने गृहीतो वापि शत्रुभिः सिंहव्रघ्रानुजातो वा वने वावनहस्तिभिः रग्गाक्रुद्धेन वग्गप्तो बद्धबन्धो गतो वा आघोर्नीतो ममातेन स्थितो कोते महार्णवे पदत्सु वाविशस्त्रेषु सङ्ग्रामे भीषदारुणे सर्वबाधासु घोरासु विदुनाभर्जितो वा स्मरन् ममैकच्चरितं नरमुच्चेत सङ्कटात् मम प्रभवात् सिंहाद्या दस्यो वैरिणस्तथा दुरादेव पलायन्ते शरदश्चरितं मम ऋषिरुवाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानां तत्रैवन्त्यधीयत तेऽपि देवा निरातङ्काः स्वाधिकारान्यथा पुरा यज्ञभागा भुजः सर्वे चक्रुर्विनिहतारयः दैत्याश्च देव्या निहते शुम्भे देवरीपौजुधि जघादविद्धङ्गशिनी तस्मिन् महग्रे तूलविक्रमे निशुम्भे च महावीर्ये शेषाः पातालमाययुः एवां भगवती देवी सा नित्यापि पुनः पुनः सम्भूय कुरुते भुव जगतः परिपालनं तयैतन्मज्जते विश्वं सैव विश्वं प्रसूयते सा जाचिता च विज्ञानं तुष्टाविद्धेन प्रयच्छति व्याप्तं तयैतत्सकलं ब्रह्माण्डं मनुजेश्वरः महाकल्या महाकाले महामारी स्वरूपया सैव काले महामारी सैव सृष्टिर्भवत्यजा स्थितिं करोति भूतानां सैव काले सनातनी भवकाले नृणां सैव लक्ष्मीर्वृद्धिप्रदा गृहे सैव भावे तथा लक्ष्मीर्विनाशायोपजायते स्तूता सम्पूजिता पुष्पैर्धूपगन्धादिभिस्तथा ददाति वित्तं पुत्रांश्च मतीं धर्मे तथा शुभाम् इति मार्कण्डेयपुराणे सावर्णीके मन्वन्तरे देवी माहात्म्ये शुम्भो निशुम्भो बोध समाप्तम्। ऋषिरुवाच एतत्ते कथितं भूप देवी माहात्म्यमुत्तमं
एवं प्रभावाशा देवी जयदं धार्यते जगत् विद्या तथैव क्रियते भगवद् विष्णु मायया तया त्वमेव वैश्यश्च तथैवन्ये विवेकिनः मज्जन्ते महिताश्चैव मोहमेष्यन्ति चापरे तामुपैहि महाराज शरणं परमेश्वरीं आराधिताशैव नृणां भोगस्वर्गावर्गदा मार्कण्ड्ये उवाच इति तस्य वचः श्रुत्वा शूरथः स नराधीपः प्रणिपत्य महाभागं तं ऋषिं संशितव्रतं निर्विन्नोति ममत्तेन रज्यापहरणेन च जगाम सद्यस्तपसे स च वैश्यो महामुने सन्दर्शनार्थमं वाया नदीपुलीन संस्थितः स च वैश्यस्तपस्तेपे देवी सूक्तं परं जपन् तौ तस्मिन् पुलिने दिव्याः कृत्वा मूर्तिं महीमयीं अर्हलाञ्च क्रतुस्तस्याः पुष्पधूपागमितर्वणैः निराहारौ जदाहारौ तन्मलस्तौ समाहितौ ददातुस्तौ बलिं चैव निजगात्रा श्रीगुक्षीतम् एवं समाराधयतु स्त्रीर्वर्षैर्जदात्मनो परितुष्टा जगद्धात्री प्रत्यक्षं प्राह चण्डिका देववाच यत् प्रार्थते त्वया भूव त्वया च कूलनन्दन मत्तस्तत् प्राप्यतां सर्वं परितुष्टा ददामि तत् मार्कण्ड्य उवाच ततो बब्लीन्पोरज्य मविभ्रंशन्न जन्मनि अत्र चैव निजं राज्यं हतशत्रुबलं बलात् सोऽपि वैश्यस्ततो ज्ञानं बब्ली निर्वीण्य मानसः ममेत्यहमिति प्राज्ञः सङ्गविच्युतिकारकं दिव्युवाच स्वल्पैरहो भीर्नृपते स्वराज्यं प्राप्स्यति भवान् हत्वारी पूर्णस्खलितं तव तत्र भविष्यति मृतश्च भूयः सम्प्राप्य जन्मदेवाद्विवश्वतः सावरणीत नाम मनुर्भावान् भुवि भविष्यति वैश्यवर्या त्वया यश्च वरस्मत्तो भीवाञ्छितः तं प्रयच्छामि संसिद्ध्यै तव ज्ञानं भविष्यति मार्कण्ड्य उवाच इति दत्त्वा तयोर्देवी यथाभिलषितं वरं बभूवान्तर्हिता सद्यो भक्त्या तभ्यामभिस्तुता एवं दिव्या वरं लब्ध्वा सूरथः क्षत्रियर्षवः शुज्याज्जन्म समाशद्य सावर्णिर्भविता मनुः एवं दिव्या वरं लब्ध्वा सूरथः क्षत्रियर्षवः सूर्याज्जन्म समाशद्य सावर्णिर्भविता मनुः एवं दिव्या वरं लब्ध्वा सूरथः क्षत्रियर्षवः सूर्याज्जन्म समाशद्य सावर्णिर्भविता मनुः इति मार्कण्डीयपुराणे सावर्णीति मन्वन्तरि देवी माहात्म्यं समाप्तम्।